श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे अष्टमः सर्गः। सुमाल्यादीनां पातालप्रवेशः। हन्यमाने बले तस्मिन् पद्मनाभेन पृष्ठतः माल्यवान् सन्निवृत्तोऽथ वेलामेत्यैवार्णवः। संरक्तनयनः कोपात् चलन्मौलिर्निशाचरः पद्मनाभमिदं प्राह वचनं पुरुषोत्तमम्। नारायण न जानीषे क्षात्रधर्मं पुरातनम् अयुद्धमनसो भीतान् अस्मान् हंसि यथेतरः। पराङ्मुखवधं पापं यः करोति सुरेश्वर सहन्ता न गतः स्वर्गं लभते पुण्यकर्मणाम्। युद्धश्रद्धाधवा तेस्ति शङ्खचक्रगदाधर अहं स्थितोऽस्मि पश्यामि बलं दर्शय यत्तव। माल्यवन्तं स्थितं दृष्ट्वा माल्यवन्तमिवाचलम् उवाच राक्षसेन्द्रं तं देवराजानुजो बली। युष्मत्तो भयभीतानां देवानां वै मया भयं राक्षसोत्सादनं दत्तं तदेतदनुपाल्यते। प्राणैरपि प्रियं कार्यं देवानां हि सदा मया सोऽहं वो निहनिष्यामि रसातलगतानपि। देवदेवं ब्रुवाणं तं रक्ताम्बुरुहलोचनं शक्त्या बिभेद संक्रुद्धः राक्षसेन्द्रो भुजान्तरे। माल्यवद्भुज निर्मुक्ता शक्तिर्घण्टाकृतस्वना हरेरुरसि बभ्राज मेघस्थेव शतह्रदा। ततस्तामेव चोत्कृष्य शक्तिं शक्तिधरप्रियः माल्यवन्तं समुद्दिश्य चिक्षेपाम्बुरुहे क्षणः। स्कन्दोत्कृष्टेव सा शक्तिः गोविन्दकरनिःसृता काङ्क्षन्ति राक्षसं प्रायान् माहेन्द्रीवाञ्जनाचलम्। सा तस्योरसि विस्तीर्णे हारभासावभासिते अपतद्राक्षसेन्द्रस्य गिरिकूटैवाशनिः। तया भिन्नतनुत्राणः प्राविशद्विपुलं तमः माल्यवान् पुनराश्वस्तः तस्थौ गिरिरिवाचलः। ततः कार्ष्णायसं शूलं कण्टकैर्बहुभिर्वृतं प्रगृह्याभ्यहनद्देवं स्तनयोरन्तरे दृढम्। तथैव रणरक्तस्तु मुष्टिना वासवानुजं ताडयित्वा धनुर्मात्रम् अपक्रान्तो निशाचरः। ततोऽम्बरे महान् शब्दः साधु साध्विति चोदितः आहत्य राक्षसो विष्णुं गरुडं चाप्यताडयत्। वैनतेयस्ततः क्रुद्धः पक्षवातेन राक्षसं व्यपोहद्बलवान् वायुः शुष्कपर्णचयं यथा। द्विजेन्द्रपक्षवातेन द्रावितं दृश्यपूर्वजं सुमाली स्वबलैः सार्धं लङ्काम् अभिमुखो ययौ।
पक्षवातबलोद्धूतः माल्यवानपि राक्षसः स्वबलेन समागम्य ययौ लङ्कां ह्रियावृतः। एवं ते राक्षसास्तेन हरिणा कमलेक्षणा बहुशः संयुगे भग्नाः हतप्रवरनायकाः। अशक्नुवन्तस्ते विष्णुं प्रतियोद्धुं भयार्दिताः त्यक्त्वा लङ्कां गता वस्तुं पातालं सह पत्न्यः। सुमालिनं समासाद्य राक्षसं रघुसत्तमा स्थिताः प्रख्यातवीर्यास्ते वंशे सालकटङ्कटे। ये त्वया निहतास्ते तु पौलस्त्या नाम राक्षसाः सुमाली माल्यवान् माली ये च तेषां पुरःसराः। सर्वे तेभ्यो महाभागाः रावणात् बलवत्तराः। न चान्यो राक्षसान् हन्ता सुरारीन् देवकण्टकान् ऋते नारायणं देवं शङ्खचक्रगदाधरम्। भवान् नारायणो देवः चतुर्बाहुः सनातनः राक्षसान् हन्तुमुत्पन्नः ह्यजेयः प्रभुरव्ययः। नष्टधर्मव्यवस्थाता काले काले प्रजाकरः उत्पद्यते दस्युवधे शरणागतवत्सलः। येषा मया तव नराधिपराक्षसानाम् उत्पत्तिरद्य कथिता सकला यथावत् भूयो निबोध रघुसत्तमा रावणस्य जन्म प्रभावमतुलं ससुतस्य सर्वम्। चिरात् सुमाली विचरद्रसातलं स राक्षसो विष्णुभयार्दितस्तदा पुत्रैश्च पौत्रैश्च समन्वितो बली ततस्तु लङ्कामवसद्धनेश्वरः। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 8मः सर्गः।